मेधिनम् अन्तरात्मरक्षाणं वन्दे नारायणं प्रभं विश्वक्सेनं तथा आख्यं भरद्वाजं कविञ्जलम् वसिष्ठादिमुनीं वन्दे वसिष्ठादिमुनीं वन्दे पाञ्चरात्र प्रवर्तकान्। कुण्डस्योत्तरे पार्श्वे त्रीन् दर्भानास्तीर्या నించైవ భృగుంచైవ ఉపగాయనం అత్యం சொல்லணும். నేను ఎలా భార్గవ గోత్రతానే భృగు. ஆமா இந்த பஞ்சகோத்திரத்துக்கும் பூர்வமான பரம்பரை அது. சுமந்தும் ஜெய்வ பிருகுஞ்சைவ உபகாயனம். அது இன்னும் விசேஷம். ஆட்டம் நீ அந்த இதுல ஒரே பார்கவ கோத்திரம் தானே, பிருகு தானே, தாயார் கோத்திரம் அது. பிருகு மகர்ஷிய உடைய பொண்ணாக அவதரிச்சாள் லக்ஷ்மி. அதனால தாயாருக்கு பிரவரு சொல்லுச்சு பார்கவ கோத்திரோத்பன்னாம் அப்படின்னு. அதனால்தான் உங்களுக்கு எல்லாம் ஆத்துல பெருமாள் தாயார் வந்து தெய்வம். அதனால்தான் வீட்டு பெருமாள் மாதிரியே தாயார். அதனால்தான் நாலாம் ஸ்தானிகா அவளுக்கும் யதிராஜதாசர் அவளுக்கும் தாயார், அவளும் பார்கவ கோத்திரத்துவா அடியேன். குண்டஸ்யோத்தரே பார்ஷ்வே த்ரீன் தர்பானாஸ்தீர்யா ஸ்வே சங்காரான் நிரூக்யா ஸ்வே ஷதிஷ்டித்யா ஓம் இதி பவித்ரம் வின்யஸ்ய ஸ்வே ஷதிஷ்டித்யா ஓம் இதி பவித்ரம் வின்யஸ்ய மூலேன தீப்தேன பர்ஹிஷா த்ரிः पर्यग्निकरणं कृत्वा उत्तरतो विसृज्य दर्भकाण्डद्वयेन नीराजनं कृत्वा तावग्नौ विसृज्य आज्यस्थालीं पुरतः कृत्वा अङ्गारानग्नीनां संयोज्य उदकग्राभ्यां पवित्राभ्यां अङ्गुष्ठानामिकाभ्यां मूलेन पुनराघारं त्रिपूया पवित्र ग्रंथिं विसृज्य अवोपस्पृश्य पवित्र ग्रंथिं विसृज्य पवित्र ग्रंथिं विसृज्य अवोपस्पृश्य प्रागग्रान् दर्भानग्नौ प्रहृत्य ॐ श्रीं सुरभ्यै नमः इत्याज्यं सुरभिमुद्रया अमृतीकृत्य दर्भाष्टकैः पिधाय चक्रमुद्रां दर्शयेत्। उष्णोदकेन सुक्ष्मो प्रक्षाल्य दर्भपञ्चकृतकूर्चेन सूक्ष्मोः मूलं मूलेन मध्यं मध्येन अग्रम् अग्रेण अस्त्रमन्त्रेण संभृज्य ॐ रं सहस्रारहुं पठ इति तमग्नौ प्रहृत्य अष्टसु दिक्षु इन्द्रारीशानान्तम् अभ्यर्चयेत्। कुण्डमभितः अधो मेखलाय ॐ कुमुदाय नमः, ॐ कुमुदाक्षाय नमः, ॐ पुण्डरीकाय नमः, ॐ वामनाय नमः, ॐ शङ्कुकर्णाय नमः, ॐ सर्पनेत्राय नमः, ॐ सुमुखाय नमः, ॐ सुप्रतिष्ठिताय नमः, मध्यममेखलाय ॐ चण्डाय नमः, ॐ प्रचण्डाय नमः, ॐ भद्राय नमः, ॐ सुभद्राय नमः, ॐ जयाय नमः, ॐ विजयाय नमः, ॐ धात्रे नमः, ॐ विधात्रे नमः, ऊर्ध्वमेखलाय ॐ लं इन्द्राय नमः, ॐ रं अग्नये नमः, ॐ हं यमाय नमः, ॐ शं निरुतये नमः। अपोपस्पृश्य ॐ वं वरुणाय नमः, ॐ यं वायवे नमः, ॐ सं कुबेराय नमः, ॐ ईं ईशानाय नमः। अपोपस्पृश्य एते। इंद्रादयः दिव्याभरण वस्त्र गंध पुष्प संयुक्ताः अग्निम् अभिमुखश्च अग्निञ्च अभिमुखश्च ध्यातव्याः। स्रुवेणाज्यमाधाय ओमवस्तुतु संसिच्य चरुम् आज्येनाभिघार्य त्रीन् परिधीन् अधो मेकलापेक्षया किंचित् दीर्घान् श्रीधर नृसिंह हयग्रीव मंत्रैः अभ्यर्चयेत्। ओम श्रीधराय नमः। ओम नृसिंहाय नमः। ओम हयग्रीवाय नमः। अग्निशान कोणयोः आधार समिधौश्च अग्निशान मंत्राभ्याम् अभ्यर्चयेत्। ओम अग्नये नमः। ओम ईशानाय नमः। अदितेनुमन्यस्वेत्यारभ्य देवसवित प्रसुवेत्यन्तेन दक्षिणाद्युत्तरान्तं समन्ततः परिषेचयेत्। ओम अदितेनुमन्यस्व। ओम अनुमतेनुमन्यस्व। ओम सरस्वतेनुमन्यस्व। देवसवित प्रसुवा। ओम पंचदश समिधान पंचदश समिधानाम समिधाना ओम पंचदश समिधानामग्रान्। ओम पंचदश समिधानामग्रान्। ओम पंचदश समिधानामग्रान्। ओम पंचदश समिधानामग्रान्। अग्रान् घृते सिञ्चन्। अग्रान् घृते सिञ्चन्। अग्रान् घृते सिञ्चन्। अग्रान् घृते सिञ्चन्। घृते घृ महाप्राण। घृते सिञ्चन्। अग्रान् घृते सिञ्चन्। पंचदश समिधानामग्रान् घृते सिञ्चन्। पंचदश समिधानाम् अग्रान् घृते सिञ्चन्। पंचदश समिधानाम् अग्रान् घृते सिञ्चन्। मुष्टिमुद्रया लक्ष्मीशं मनसा ध्यायन्। मुष्टिमुद्रया लक्ष्मीशं मनसा ध्यायन्। मुष्टिमुद्रया लक्ष्मीशं मनसा ध्यायन्। मुष्टिमुद्रया लक्ष्मीशं मनसा ध्यायन्। सकृदेव मूलेन जुहुयात्। सकृदेव मूलेन जुहुयात्। सकृदेव मूलेन जुहुयात्। सकृदेव मूलेन जुहुयात्। मुष्टिमुद्रया लक्ष्मीशं मनसा ध्यायन्। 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 सकृदेव मूलेन जुहुयात्। पंचदश समिधानामग्रान् घृते सिञ्चन्। मुष्टिमुद्रया लक्ष्मीशं मनसा ध्यायन्। सकृदेव मूलेन जुहुयात्। पंचदश समिधानामग्रान् घृते सिञ्चन्। मुष्टिमुद्रया लक्ष्मीशं मनसा ध्यायन्। सकृदेव मूलेन जुहुयात्। पंचदश समिधानामग्रान् घृते सिञ्चन्। मुष्टिमुद्रया लक्ष्मीशं मनसा ध्यायन्। सकृदेव मूलेन जुहुयात्। पंचदश समिधानामग्रान् घृते सिञ्चन्। मुष्टिमुद्रया लक्ष्मीशं मनसा ध्यायन्। सकृदेव मूलेन जुहुयात्। ಕುಶಕೂರ್ಚ ವೇಷ್ಟಿತ ವಾಮಕರತಲೆ. ಕುಶಕೂರ್ಚ ವೇಷ್ಟಿತ ವಾಮಕರತಲೆ. ಕುಶಕೂರ್ಚ ವೇಷ್ಟಿತ ವಾಮಕರತಲೆ. ಕುಶಕೂರ್ಚ ವೇಷ್ಟಿತ ವಾಮಕರತಲೆ. ಆಜ್ಯ ಕುಶಕೂರ್ಚ ವೇಷ್ಟಿತ ವಾಮಕರತಲೆ ಆಜ್ಯಪಾತ್ರಂ ನಿಧಾಯ. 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 ಸ್ರುವೇಣಾಜ್ಯಮಾದಾಯ. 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 ನಿರುತಿ ದೇಶಮಾರಭ್ಯ ಈಶಾನದೇಶಪರ್ಯಂತಂ. ನಿರೃತಿ ದೇಶಮಾರಭ್ಯ ಈಶಾನದೇಶಪರ್ಯಂತಂ. ನಿರೃತಿ ದೇಶಮಾರಭ್ಯ ಈಶಾನದೇಶಪರ್ಯಂತಂ. ನಿರೃತಿ ದೇಶಮಾರಭ್ಯ ಈಶಾನದೇಶಪರ್ಯಂತಂ. ಪ್ರಜಾಪತಯೇ ಸ್ವಾಹೇತಿ ಪ್ರಥಮಾಧಾರ ಭೂತ್ವಾ. ಪ್ರಜಾಪತಯೇ ಸ್ವಾಹೇತಿ ಪ್ರಥಮಾಧಾರಂ ಭೂತ್ವಾ. ಪ್ರಜಾಪತಯೇ ಸ್ವಾಹೇತಿ ಪ್ರಥಮಾಧಾರಂ ಭೂತ್ವಾ. ಪ್ರಜಾಪತಯೇ ಸ್ವಾಹೇತಿ ಪ್ರಥಮಾಧಾರಂ ಭೂತ್ವಾ. ಧ್ರುವೇಣಾಜ್ಯಮಾದಾಯ ನಿರೃತಿ ದೇಶಮಾರಭ್ಯ ಈಶಾನದೇಶಪರ್ಯಂತಂ ಪ್ರಜಾಪತಯೇ ಸ್ವಾಹೇತಿ ಪ್ರಥಮಾಘಾರಂ ಹುತ್ವಾ. ಓಂ ಪ್ರಜಾಪತಯೇ ಸ್ವಾಹಾ. ಪ್ರಜಾಪತಯ ಇದನ್ನ ಮಮ. ಸುವೇಣಾಜ್ಯಮಾದಾಯ ನಿರೃತಿಂ ದೇಶಮಾರಭ್ಯ ಈಶಾನದೇಶಪರ್ಯಂತಂ ಪ್ರಜಾಪತಯೇ ಸ್ವಾಹೇತಿ ಪ್ರಥಮಾಘಾರಂ ಹುತ್ವಾ. ಓಂ ಪ್ರಜಾಪತಯೇ ಸ್ವಾಹಾ. ಪ್ರಜಾಪತಯ ಇದನ್ನ ಮಮ. ಸ್ರುವೇಣಾಜ್ಯಮಾದಾಯ ನಿರೃತಿಂ ದೇಶಮಾರಭ್ಯ ಈಶಾನದೇಶಪರ್ಯಂತಂ ಪ್ರಜಾಪತಯೇ ಸ್ವಾಹೇತಿ ಪ್ರಥಮಾಘಾರಂ ಹುತ್ವಾ. ಓಂ ಪ್ರಜಾಪತಯೇ ಸ್ವಾಹಾ. ಪ್ರಜಾಪತಯ ಇದನ್ನ ಮಮ. ಸ್ರುವೇಣಾಜ್ಯಮಾದಾಯ ನಿರೃತಿಂ ದೇಶಮಾರಭ್ಯ ಈಶಾನದೇಶಪರ್ಯಂತಂ ಪ್ರಜಾಪತಯೇ ಸ್ವಾಹೇತಿ ಪ್ರಥಮಾಘಾರಂ ಹುತ್ವಾ. ಓಂ ಪ್ರಜಾಪತಯೇ ಸ್ವಾಹಾ. ಪ್ರಜಾಪತಯ ಇದನ್ನ ಮಮ. ಪುನಃಸ್ರುವೇಣಾಜ್ಯಮಾದಾಯ ವಾಯವ್ಯದೇಶಮಾರಭ್ಯ ಆಗ್ನೇಯದೇಶಪರ್ಯಂತಂ ಇಂದ್ರಾಯ ಸ್ವಾಹೇತಿ ದ್ವಿತೀಯಾಘಾರಂ ಹುತ್ವಾ. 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 ಓಂ ಇಂದ್ರಾಯ ಸ್ವಾಹ. ಇಂದ್ರಾಯ ಇದನ್ನ ಮಮ. ಓಂ ಇಂದ್ರಾಯ ಸ್ವಾಹಾ. ಇಂದ್ರಾಯ ಇದನ್ನ ಮಮ. ಓಂ ಇಂದ್ರಾಯ ಸ್ವಾಹಾ. ಇಂದ್ರಾಯ ಇದನ್ನ ಮಮ. ओम इंद्राय स्वाहा। इंद्राय इदं नमः। ओम इंद्राय स्वाहा। इंद्राय इदं नमः। वेष्टितवामकरतले क्लास जहाँ तक हो गए वहाँ आज्यपात्रं निधाय श्रुवेणाज्यमादाय निरृतिदेशमारभ्य ईशानदेशपर्यन्तं प्रजापतये स्वाहेति प्रथमाघारं हुत्वा ॐ प्रजापतये स्वाहा। प्रजापतय इदं नमः। पुनस्त्रुवेणाज्यमादाय वायव्यदेशमारभ्य आग्नेयदेशपर्यन्तम् इंद्राय स्वाहेति द्वितीयाघारं हुत्वा ॐ इंद्राय स्वाहा। इंद्राय इदं नमः। कुशकूर्चवेष्टितवामकरतले आज्यपात्रं निधाय स्रुवेणाज्यमादाय निरतिदेशमारभ्य ईशानदेशपर्यन्तं प्रजापतये स्वाहेति प्रथमाघारं भूत्वा ॐ प्रजापतये स्वाहा। प्रजापतय इदं नमः। पुनस्त्रुवेणाज्यमादाय वायव्यदेशमारभ्य आग्नेयदेशपर्यन्तं इंद्राय स्वाहेति द्वितीयाघारं हुत्वा ॐ इंद्राय स्वाहा। इंद्राय इदं नमः। कुशकूर्चवेष्टितवामकरतले आज्यपात्रं निधाय स्वेनाज्यमादाय निरतिदेशमारभ्य ईशानदेशपर्यन्तं प्रजापतये स्वाहेति प्रथमाघारं हुत्वा ॐ प्रजापतये स्वाहा। प्रजापतय इदं नमः। पुनस्त्रुवेणाज्यमादाय वायव्यदेशमारभ्य आग्नेयदेशपर्यन्तम् इंद्राय स्वाहेति द्वितीयाघारं हुत्वा ॐ इंद्राय स्वाहा। इंद्राय इदं नमः। ॐ सोमाय अग्नेरुत्तरदेशे ॐ सोमाय स्वाहा। सोमाय इदं नमः। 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 दक्षिणपूर्वदेशे ॐ अग्नये स्वाहा। अग्नय इदं दक्षिणपूर्वदेशे ॐ अग्नये स्वाहा। अग्नय इदं नमः। दक्षिणपूर्वदेशे ॐ अग्नये स्वाहा। अग्नय इदं नमः। दक्षिणपूर्वदेशे ॐ अग्नये स्वाहा। अग्नय इदं नमः। अग्नेरुत्तरदेशे ॐ सोमाय स्वाहा। सोमाय इदं नमः। दक्षिणपूर्वदेशे ॐ अग्नये स्वाहा। अग्नय इदं नमः। अग्नेरुत्तरदेशे ॐ सोमाय स्वाहा। सोमाय इदं नमः। दक्षिणपूर्वदेशे ॐ अग्नये स्वाहा। अग्नय इदं नमः। अग्नेरुत्तरदेशे ॐ सोमाय स्वाहा। सोमाय इदं नमः। दक्षिणपूर्वदेशे ॐ अग्नये स्वाहा। अग्नय इदं नमः। अग्नेरुत्तरदेशे ॐ सोमाय स्वाहा। सोमा इदन्नोम दक्षिण पूर्वदेशे ओम अग्नये स्वाहा अग्नये इदन्नोम। अग्निमध्ये ओम भो स्वाहा अग्नय इदन्न मम ओम भुव स्वाहा वायव इदन्न मम ओगुं सुभ स्वाहा सूर्याय इदन्न मम ओम भूर्भुव सुभ स्वाहा प्रजापतय इदन्न मम। अग्निमध्ये ओम भू स्वाहा अग्नेदन्न मम ओम भुव स्वाहा वायव इदन्न मम ओम सुव स्वाहा सूर्याय इदन्न मम ओम भूर्भुव सुव स्वाहा प्रजापतय इदन्न मम। अग्निमध्ये ओम भू स्वाहा अग्नेदन्न मम ओम भुव स्वाहा वायव इदन्न मम ओम गुं सुव स्वाहा सूर्याय इदन्न मम ओम भूर्भुव सुव स्वाहा प्रजापतय इदन्न मम। अग्निमध्ये ओम भू स्वाहा अग्नेदन्न मम ओम भुव स्वाहा वायव इदन्न मम ओम गुं सुव स्वाहा सूर्याय इदन्न मम ओम भूर्भुव सुव स्वाहा प्रजापतय इदन्न मम। ओम अंगिनी चलो पंचदश समिधा पंचदश समिधानामग्रान् घृते सिञ्चन् मुष्टिमुद्रया लक्ष्मीशं मनसा ध्यायन् सकृदेव मूलेन जुहुयात् कुशकूर्चवेष्टितवामकरतले आज्यपात्रं निधाय स्रुवेणाज्यमादाय निर्वृतिदेशमारभ्य ईशानदेशपर्यन्तं प्रजापतये स्वाहेति प्रथमाघारं हुत्वा ॐ प्रजापतये स्वाहा प्रजापतय इदं मम। पुनस्रुवेणाज्यमादाय वायव्यदेशमारभ्य आग्नेयदेशपर्यन्तम् इन्द्राय स्वाहेति द्वितीयाघारं हुत्वा ॐ इन्द्राय स्वाहा इन्द्राय इदन्न मम। अग्नेरुत्तरदेशे ॐ सोमाय स्वाहा सोमाय इदन्न मम। दक्षिणपूर्वदेशे ॐ अग्नये स्वाहा अग्नय इदन्न मम। अग्निमध्ये ॐ भू स्वाहा अग्नय इदन्न मम। ॐ भुव स्वाहा वायव इदन्न मम। ओगुं सुव स्वाहा सूर्यायेदन्न मम। ॐ भूर्भुव सुव स्वाहा प्रजापतय इदन्न मम। पंचदश समिधानामग्रान् घृते सिञ्चन् मुष्टिमुद्रया पंचदश समिधानामग्रान् घृते सिञ्चन् पंचदश समिधानामग्रान् घृते सिञ्चन् मुष्टिमुद्रया लक्ष्मीशं मनसा ध्यायन् सकृदेव मूलेन जुहुयात् कुशकूर्चवेष्टितवामकरतले आज्यपात्रं निधाय स्रुवेणाज्यमादाय निरतिदेशमारभ्य ईशानदेशपर्यन्तं प्रजापतये स्वाहेति प्रथमाघारं हुत्वा ॐ प्रजापतये स्वाहा प्रजापतय इदं पुनस्रुवेणाज्यमादाय वायव्यदेशमारभ्य आग्नेयदेशपर्यन्तम् इंद्राय स्वाहेति द्वितीयाघारं हुत्वा ॐ इंद्राय स्वाहा इंद्राय इदन्न मम अग्नेरुत्तरदेशे ॐ सोमाय स्वाहा सोमाय इदन्न मम दक्षिणपूर्वदेशे ॐ अग्नये स्वाहा अग्नये इदन्न मम अग्निमध्ये ओम भूर्भुव ओम भू स्वाहा अग्नये इदन्न मम ओम भुव स्वाहा वायव ओम भूर्भुव सुव स्वाहा प्रजापतय इदन्न मम पंचदश समिधानामग्रान् घृते सिञ्चन् मुष्टिमुद्रया लक्ष्मीशं मनसा ध्यायन् सकृदेव मूलेन जुहुयात् कुशकूर्चवेष्टितवामकरतले आज्यपात्रं निधाय स्रुवेणाज्यमादाय निरतिदेशमारभ्य ईशानदेशपर्यन्तं प्रजापतये स्वाहेति प्रथमाघारं हुत्वा ॐ प्रजापतये स्वाहा प्रजापतय इदन्न मम पुनस्रुवेणाज्यमादाय वायव्यदेशमारभ्य आग्नेयदेशपर्यन्तम् इंद्राय स्वाहेति द्वितीयाघारं हुत्वा ॐ इंद्राय स्वाहा इंद्राय इदन्न मम अग्नेरुत्तरदेशे ॐ सोमाय स्वाहा सोमाय इदन्न मम दक्षिणपूर्वदेशे ॐ अग्नये स्वाहा अग्नये इदन्न मम अग्निमध्ये ॐ भू स्वाहा अग्नये इदन्न मम ॐ भुव स्वाहा वायवे इदन्न मम ॐ सुव स्वाहा सूर्याय इदन्न मम ॐ भूर्भुव सुव स्वाहा प्रजापतय इदन्न मम। ध्यानं त्रिशीर्षकं सप्तहस्तं त्रिपादं सप्तजिह्वकं ध्यानं द्विशीर्षकं सप्तहस्तं त्रिपादं सप्तजिह्वकं द्विशीर्षकं सप्तहस्तं त्रिपादं सप्तजिह्वकं द्विशीर्षकं सप्तहस्तं त्रिपादं सप्तजिह्वकम्। वरदं शक्तिपाणिं च बिभ्राणं सृक्सृवौ तथा वरदं शक्तिपाणिं च बिभ्राणं पाणिं च बिभ्राणं सुक्सृवौ तथा वरदं शक्तिपाणिं च बिभ्राणं सुक्सृवौ तथा वरदं शक्तिपाणिं च बिभ्राणं सुक्सृवौ तथा द्विशीर्षकं सप्तहस्तं त्रिपादं सप्तजिह्वकं वरदं शक्तिपाणिं च बिभ्राणं सुक्सृवौ तथा द्विशीर्षकं सप्तहस्तं त्रिपादं सप्तजिह्वकं वरदं शक्तिपाणिं च बिभ्राणं सुक्सृवौ तथा। द्विशीर्षकं सप्तहस्तं त्रिपादं सप्तजिह्वकं वरदं शक्तिपाणिं च बिभ्राणं सृक्सृवौ तथा द्विशीर्षकं सप्तहस्तं त्रिपादं सप्तजिह्वकं वरदं शक्तिपाणिं च बिभ्राणं शुश्रुवो तथा ऋषीर्चकं सप्तहस्तं त्रिपादं सप्तजिह्वकं वरदं शक्तिपाणीं च बिभ्राणं शुश्रुवो तथा द्विशीर्षकं सप्तहस्तं त्रिपादं सप्तजिह्वकं वरदं शक्तिपाणीं च बिभ्राणं शुश्रुवो तथा। अभीतिदं चर्मधरं वामे चाज्यधरं करे। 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 सहस्रादित्य संकाशं द्विशीर्षं सप्तहस्तकं। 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 अभीतिदं चर्मधरं वामे चाज्यधरं करे। सहस्रादित्य संकाशं द्विशीर्षं सप्तहस्तकं। अभीतिदं चर्मधरं वामे चाज्यधरं करे। सहस्रादित्य संकाशं द्विशीर्षं सप्तहस्तकं। अभीतिदं चर्मधरं वामे चाज्यधरं करे। सहस्रादित्य संकाशं द्विशीर्षं सप्तहस्तकम्। शङ्खं चक्रं शुश्रुवौ च शङ्खं चक्रं। अच्छा। सप्तजिह् त्रिनयनं त्रिपादं पाटलप्रभं। सप्तजिह्वं त्रिनयनं त्रिपादं पाटलप्रभं। सप्तजिह्वं त्रिनयनं त्रिपादं पाटलप्रभं। सप्तजिह्वं त्रिनयनं त्रिपादं पाटलप्रभं। सप्तजिह्वं त्रिनयनं त्रिपादं पाटलप्रभं। अंजलिं मुख्यहस्ताभ्याम इतरैर्बाहुभिरमे। अंजलिं मुख्यहस्ताभ्याम इतरैर्बाहुभिरमे। अंजलिं बाहुभिरमे। अंजलिं मुख्यहस्ताभ्याम इतरैर्बाहुभिरमे। अंजलिं मुख्यहस्ताभ्याम इतरैर्बाहुभिरमे। बाहुभिरमे அப்படி இருக்கு. सप्तजिह्वं त्रिनयनं सप्तजिह्वं त्रिनयनं त्रिपादं पाटलप्रभम् अंजलिं मुख्यहस्ताभ्यामितरैर्बाहुभिरमे। सप्तजिह्वं त्रिनयनं त्रिपादं पाटलप्रभम् अंजलिं मुख्यहस्ताभ्यामितरैर्बाहुभिरमे। सप्तजिह्वं त्रिनयनं त्रिपादं पाटलप्रभम् अंजलिं मुख्यहस्ताभ्यामितरैर्बाहुभिरमे। शङ्खं चक्रं शुश्रुवौ च दधानं शक्तिमायुधम्। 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 कुण्डमध्ये स्थितं ध्यायेत् अग्निं स्वाहापतिं गुरुः। कुण्डमध्ये वा? कुण्डमध्ये अथवा कुण्डपद्मे रेण्डु वेच्चुकोलाम। कुण्डपद्मे स्थितं ध्यायेत् अग्निं स्वाहापतिं गुरुः। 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 शङ्खं चक्रं शुश्रुवौ च दधानं शक्तिमायुधं। कुण्डमध्ये स्थितं ध्यायेत् अग्निं स्वाहापतिं गुरुः। शङ्खं चक्रं शुश्रुवौ च दधानं शक्तिमायुधं। कुण्डमध्ये स्थितं ध्यायेत् अग्निं स्वाहापतिं गुरुः। शङ्खं चक्रं शुश्रुवौ च दधानं शक्तिमायुधं। कुण्डमध्ये स्थितं ध्यायेत् अग्निं स्वाहापतिं गुरुः। स्वाहापतिं गुरुः। त्रिपादं सप्तजिह्वकं वरदं शक्तिपाणिं च बिभ्राणं शुश्रुवौ तथा अभीतिदं चर्मधरं वामे चाज्यधरं करे सहस्रादित्यसङ्काशं द्विशीर्षं सप्तहस्तकं सप्तजिह्वं त्रिनयनं त्रिपादं पाटलप्रभम् अञ्जलिं मुख्यहस्ताभ्यामितरे बाहुभीरमे। शङ्खं चक्रं शुश्रुवौ च दधानं शक्तिमायुधं। कुण्डमध्ये स्थितं ध्यायेत् अग्निं स्वाहापतिं गुरुः। ध्यायनं द्विशीर्षकं सप्तहस्तं त्रिपादं सप्तजिह्वकं वरदं शक्तिपाणिं च बिभ्राणं शुश्रुवौ तथा अभीतिदं चर्मधरं वामे चाज्यधरं करे सहस्रादित्यसङ्काशं द्विशीर्षं सप्तहस्तकं सप्तजिह्वं त्रिनयनं त्रिपादं पाटलप्रभम् अञ्जलिं मुख्यहस्ताभ्यामितरैर्बाहुवीरमे। शङ्खं चक्रं शुश्रुवौ च दधानं शक्तिमायुधं। कुण्डमध्ये स्थितं ध्यायेत् अग्निं स्वाहापतिं गुरुः। द्विशीर्षकं सप्तहस्तं त्रिपादं सप्तजिह्वकं वरदं शक्तिपाणिं च बिभ्राणं शुश्रुवौ तथा अभीतिदं चर्मधरं वामे चाज्यधरं करे सहस्रादित्यसङ्काशं द्विशीर्षं सप्तहस्तकं सप्तजिह्वं त्रिनयनं त्रिपादं पाटलप्रभम् अञ्जलिं मुख्यहस्ताभ्यामितरे बाहुवीरमे। शङ्खं चक्रं शुश्रुवौ च दधानं शक्तिमायुधं। कुण्डमध्ये स्थितं ध्यायेत् अग्निं स्वाहापतिं गुरुः। द्विशीर्षकं सप्तहस्तं त्रिपादं सप्तजिह्वकं वरदं शक्तिपाणिं च बिभ्राणं शुश्रुवौ तथा अभीतिदं चर्मधरं वामे चाज्यधरं करे सहस्रादित्यसङ्काशं।